श्रीगुरुभ्यो नमः। हरिः ओम्। आगमार्थं तु गमनार्थं रक्षताम् गुरुघण्टारवन्नित्यं देवताह्वानलाञ्छनम् एष रक्षोहर श्रीमान्तर्वासविनाशनः अनेन घण्टामभ्यर्थवादयेत्ताम्रोहरम् देहो देवालय प्रोक्तो जीवो देवस्सदाशिवः त्यजेदज्ञाननिर्माल्यं सोऽहं भावेन पूजयेत् उत्तप्तोज्ज्वलकाञ्चनेन रचितं तुङ्गाङ्गरङ्गस्थलम् शुद्धस्फाटिकभित्तिका विलसितैः स्तम्भैश्च हैमेषुभैः द्वारैश्चामररत्नाजहिषते शोभामही पण्डितैः तत्रान्नीरपि चित्रशृङ्खध्वनिः प्रोद्भासते स्वस्तिकैः मुक्ताजालविलम्ब्रमण्डपयुधैश्च सोपानकैः नानारत्ननिर्मितैश्चकलैरत्यन्तशोभापकम् माणिक्योज्ज्वलदीपदीप्तिरचिते लक्ष्मीविलासात्मनं ध्यायेर्मण्डपमूर्तनेषु कलहैः एवमिदं साधकः मण्डपं ध्यात्वा द्वारपालकपूजां करिष्ये। ओं पूर्वद्वारे द्वारश्री नमः, धात्रे नमः, विधात्रे नमः, दक्षिणद्वारे द्वारश्री नमः, चन्दा नमः, प्रथमदा नमः, पश्चिमद्वारे द्वारश्री नमः, जजा नमः, विजया नमः, उत्तरद्वारे द्वारश्री नमः, शङ्खनिधये नमः, पुष्पनिधये नमः, द्वारपालकपूजां समर्पयामि। ओं ह्रीं परमात्माद्यशेष गुरुवारम्भयक्रमेण स्वगुरुमातां यावत्ताः प्रणौमि। आश्रमन्द्रस्य पृथिव्याः मेरुपृष्ठऋषिः सुतलं छन्दः कूर्मो देवता आधारशक्तिकमलासराजवः प्रच्युत्वया धृतालोका देवीत्वमुष्टुनाधारयमान् देवी पवित्रं गुरुशासनं कूर्पासनाय नमः। अपसर्पन्तु ते भूता ये भूता भूमि संस्थिताः ये भूता विघ्नकर्तारस्तेन सन्दुराचनादीक्ष्णदमश्रमः काया कल्पान्ततः नोपमाभिरमाय वस्तुभ्यमनुज्ञान् धातुमर्हसि क्रामन्तो भूताद्या सर्वे ते भूमिभारकाः सर्वेषां विरोधेन ब्रह्मकर्मसमारभे। ओं शं रं लं यं अस्त्राय फट्। ओं गुरुभ्यो नमः। गङ्गणपतये नमः। दुर्गाजीमाक्षं क्षेत्रमालामसं सरस्वती नमः। परमात्मने नमः। प्रणवस्य परब्रह्मर्षिः देवी गायत्री छन्दः परब्रह्म परमात्मा देवता प्राणायामे विनियोगः। ओं भूः ओं भुवः ओं सुवः ओं महः ओं जनः ओं तपः ओं सत्यम्। ओमापो ज्योतिरसोमदं ब्रह्मभूर्भुवः स्वरोम्। ओं नमो नारायणाय। गंगाद्या सर्वतीर्था सन्निहिता सन्तु श्रीगंगे श्रीभागीरथी तच्छञ्जोनावृणीमहे गातुं यज्ञाजा गातुं यज्ञमरजे दैवे स्वस्तिरस्मार्भेभ्यः ऊर्ध्वञ्जिगातु भैषतं छन्दोस्फुटपरे ऐषञ्जोस्फुरे। ओं शान्ति शान्ति शान्तिः। आत्मशरीरशुद्धिरस्तु कलशात्मङ्गरिषे कलहस्य मुखे विष्णुकण्ठे रुद्रसमाहिताः मूले तत्र स्थितो ब्रह्मा मध्ये मातृगणा स्वाहा कक्षोऽग्रासवे तद्वीपावृन्दाः ऋग्वेदोधैर्वेदोक्षद्रवणः अङ्गैष्टसैनासुरवे कलहं सुमाहिताः त्रिगायत्रिः सावित्री शान्तिपुष्टिकरी तथा आयान्तोमपदेहस्य दक्षिणकारकाः सर्वे समुद्रासहितस्तीर्थार्जदानताः गङ्गे च यवने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। कलशदेवताभ्यो नमः। ध्यान आवाहनादि षोडशोपचारपूजा समर्पयामि। स्वदक्षिणदिग्भागे भूमौ चतुस्रमण्डलं कृत्वा व्यापकमण्डलाय नमः इति सम्पूज्य रक्षानिधमाधारं शङ्खन्निधाय ओम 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 इति प्रणवेन जलमापूर्य शङ्खाय नमः। चक्राय नमः। क्षं ऋषि भव ठम् अमृती भव। शङ्खं चन्द्रार्कदैवत्यं मध्ये वरुणदेवता पृष्ठे प्रजापतिस्तत्र अग्रे गङ्गा सरस्वती पाञ्चजन्याय पद्मगर्भाय धीमहि तन्न शङ्खप्रचोदयात् पाञ्चजन्याय पद्मगर्भाय धीमहि तन्न शङ्खप्रचोदयात् पाञ्चजन्याय पद्मगर्भाय धीमहि तन्न शङ्खप्रचोदयात् शङ्करेर्थं गर्भोदकेन निक्षिप्य देवस्य मूर्ध्निस्त्रि प्रोक्ष्य पूजोपकरणं प्रोक्ष्य आत्मानं प्रोक्ष्य शङ्खमध्यस्य सन्तोजं भ्रावितं केशवोपरि अङ्गलग्नं मनुष्याणां ब्रह्महत्यायुतं दहेत्। आत्मने नमः। अन्तरात्मने परमात्मने नमः। गन्धपुष्पाक्षतधूपदीपनिवेद्य नमस्कारात् समर्पयामि। भूदीपदेवी रूपस्त्वं कर्मसाखीः विग्रहत यावत् कर्मसमाप्तिः स्यात् तावत् त्वं शुक्रो भव दीपाधारयन्त्रार्वः महालक्ष्मी नमः। षोडशोपचारपूजा समर्पयामि। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तरे। ओं स्वस्ति श्रीकृष्णकृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्य अद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनशकवर्षे बौद्धावतारे अस्मिन् वर्तमाने व्यावहारिके प्रभवारिष्टिसंवत्सराणां मध्ये क्रोधीनां संवत्सरस्य दक्षिणाजने वर्षऋतौ भाद्रपदमासे शुक्लपक्षे अद्य पंचम्यां तिथौ वासरस्तु भानुवासरयुक्तायां शुभवार शुभयोग शुभकरण शुभतिथि शुभनक्षत्रयुक्तायाम् एवं गुणविशेषण विशिष्टायां शुभतिथौ निर्माणस्यष्टकाम्यार्थफलसिद्ध्यर्थं करिष्यमाणकर्मणः निर्विघ्नेन परिसमाप्त्यर्थं श्रीमहागणाधीश्वरस्य पूर्णानुग्रहप्रसादसिद्ध्यर्थं महागणपति पूजां करिष्ये। ओम हस्ते दूर्वाक्षरान् गृहीत्वा गणपतिं ध्यायेत्।
गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्त्वं ज्येष्ठनाथं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः ॐ भूर्भुवस्वरों श्रीं महागणाधीश्वरम् आवाहयामि आवाहित महागणाधीश्वराय नमः ध्यानं समर्पयामि आवाहनं वाद्यमर्घ्यम् आदमस्नानमस्त्रमोदुमाग्रयुक्तावपूजां करिष्ये ओम सुमुखाय नमः एकदन्ताय नमः कपिलाय नमः गजकर्णकाय नमः लंबोदराय नमः विकटाय नमः विघ्नराजाय नमः गणाधिपाय नमः धूम्रकेतवे नमः गणाध्यक्षाय नमः भालचन्द्राय नमः गजाननाय नमः महागणपतये नमः द्वादशनामपूजां समर्पयामि वनस्पतिरसोत्पन्नोद्धाज्यो धूपोत्तमाग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि साध्यं त्रिवर्तसंयुक्तमन्यः वर्तं मया दीपं ग्रहाणदेवेश त्रैलोक्यसमिरापः उद्दीप्तस्नातवेदोर्गन्धरतम्बमा स्वरोगश्चमह्यमावह जीवनं च दिशो दिशा दीपं दर्शयामि नैवेद्यार्थे विश्वामित्र ऋषे गायत्री छन्दस्सविता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहे धियो यो न प्रचोदयात् क्षममृते भव सत्यं त्वर्तेन हृदं त्वास्तेर्वर्षिञ्चामि महागणपतये नमः नैवेद्यार्थे इदं कदलीफलं नमः नैवेद्यं निवेदयामि तत्सदफलवस्तु अमृतोपस्रमदे स्वाहा ॐ प्राणाय स्वाहा पानाय स्वाहा ज्ञानाय स्वाहा दानाय स्वाहा समानाय स्वाहा ॐ ब्रह्मणे स्वाहा कृपया परिरह्यतामृतपानीयं समर्पयामि महागणपतये नमः समर्पित कदलीफलं नमः नैवेद्यं विसर्जयामि तृप्तिरस्तु कुम्भोदराय नमः तृप्तिरस्तु सकलाराधनै स्वस्तिनमस्तु क्षेत्रस्याधिपतिं प्रार्थयेत् ॐ क्षेत्रस्य पतिनावजगं हितेने विनामसे रामश्वं पोषयत्नासरो वृणादीक्षे क्षेत्रपालाय नमः वास्तोष्पदे प्रजानी ह्यस्मान् स्वामेषो अनमेवो भवानः यत्त्वेमहे प्रतिदन्नो जनस्पसन्न एतद्विपदेशन्दे अमी भावास्तोष्पदे विश्वारूपाण्याभिषन् सखा सुषेव एदनः गणपतिक्षेत्रपालवास्तोष्पदिभ्यां नमः प्रार्थयामि नमस्करोमि हिरण्यगर्भः समवर्तनाग्रे भूतस्थिरातः पुतरेक आसीत् सदाधार पृथिवीं जामते मां कस्मै देवाय हविषा विधेम सुवर्णपुष्पदक्षिणां समर्पयामि ॐ सुमुखश्चैकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूम्रकेतुर्गणाध्यक्षः पालचन्द्रो गजाननः द्वादशैतानि नामानि पुटेषु विद्यारम्भे विवाहेश प्रमेशे दर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य जायते शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनौ ध्यायेत् सर्वविघ्नोपशान्तरे ॐ स्वस्ति श्रीकृष्ण कृष्णाद्य भगवतो महापुरुषस्य वासुदेवस्य विष्णोराज्ञया प्रवर्तमानस्याद्य ब्रह्मणः द्वितीयपरार्धे श्वेतवराह कल्पे वयुस्वतन्त्रे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे महामेरोर्दक्षिणे पार्श्वे गोदावर्याः गोकर्णमण्डले शालिवाहनशकवर्षे बौद्धावतारे अस्मिन् वर्तमानेन व्यावहारिके प्रभवारे संवत्सराणां मध्ये क्रोधिनां संवत्सरस्य दक्षिणाग्ने वर्षवतौ भाद्रपदमासे शुक्लपक्षे अद्य पञ्चभ्यां तिथौ वासरस्तु भानुवादुरिक्तायां शुभवार शुभयोग शुभकर्ण शुभतिथिनायाम् एवं गुणविशेषयुक्तायां शुभतिथौ मम उपात्तुदक्षेद्वारा श्रीपरमेश्वर प्रीत्यर्थम् अनादि अविद्यावासरजा प्रवर्तमाने अस्मिन् महति संसारचक्रे विचित्राभिः कर्मगतिभिः विचित्रासु अनेकासु पशुपक्षिमृगादिकोषु पुनः पुनः अनेकथा जनित्वाकेनाम् पुण्यकर्मविशेषण इदानीन्तनमनुष्ये द्विजन्मविशेषं प्राप्तवतोः अद्यतने शोकाग्रप्रोणां भावधेयस्य श्रियान् चक्रवर्तिनामधेयस्य पुष्यानक्षत्रे कर्काटकराशौ जातस्य नैरा नाम्याः शतभिषानक्षत्रे कुम्भराशौ जातायाः दिव्या शशिधरनामधेयस्य पूर्वाषाढानक्षत्रे जातस्य प्रदीपनामधेयस्य पूर्वाभाद्रानक्षत्रे जातस्य कवितानाम्याः उत्तराषाढानक्षत्रे जातायाः चन्द्रकलानाम्याः रेवतीनक्षत्रे मीनराशौ जातायाः शशिकलानाम्याः श्रवणानक्षत्रे जातायाः प्रजाक्षी नाम्याः उत्तराभाद्रानक्षत्रे जातायाः दिव्यानाम्याः पूर्वाभाद्रानक्षत्रे जातायाः पुष्पा मंजुनाथनामधेयस्य हस्तानक्षत्रेणातस्य त्रिवनेशनामधेयस्य विशाखानक्षत्रेणातस्य बसवराजनामधेयस्य मूलानक्षत्रेणातस्य मिथुन गौडनामधेयस्य मघानक्षत्रेणातस्य गणेशनामधेयस्य श्लेषानक्षत्रेणातस्य सुप्रीनाम्याः स्वातिनक्षत्रे तुलाराशौ जातायाः सिद्धयनामधेयस्य शतभिषानक्षत्रे जातस्य लिङ्गराजनामधेयस्य भरणीनक्षत्रेणातस्य रञ्जितनामधेयस्य आश्लेषानक्षत्रेणातस्य राघवेन्द्रनामधेयस्य शतभिषानक्षत्रेणातस्य शिवसुन्दरनामधेयस्य आश्लेषानक्षत्रेणातस्य सुमन्तनामधेयस्य शतभिषानक्षत्रेणातस्य हे लक्ष्मीनाम्याः उत्तराषाढानक्षत्रेणातायाः स्वयं नामधेयस्य रोहिणीनक्षत्रे जातस्य लतानाम्याः वरणीनक्षत्रेणातायाः
महेश नामधेयस्य मघानकृतेनास्य सौन्दर्यानाम्याः शतभिषानकृतेनादाजः पुष्पा सतीश नामधेयस्य रोहिणी नक्षत्रेणातस्य लक्ष्मी नाम्याः उत्तराषाढा नक्षत्रेणादाजः मृत्युञ्जय नामधेयस्य विशाखा नक्षत्रे ज्ञातस्य बोधन नामधेयस्य उत्तराषाढा नक्षत्रेणातस्य पवन कुमार नामधेयस्य स्थानकृतेनातस्य पुष्पलता नाम्याः स्थानकृतेनादाजः नागराज नायक नामधेयस्य अनुराधा नक्षत्रेणातस्य हेमलता नाम्याः उत्तराषाढा नक्षत्रेणादाजः हेमावती नाम्याः पुष्या नक्षत्रेणादाजः मल्लिकार्जुन नामधेयस्य पुष्या नक्षत्रेणातस्य तेज गणपति नायक नामधेयस्य मूला नक्षत्रेणातस्य प्रदीप नामधेयस्य चित्ता नक्षत्रेणातस्य विद्या नाम्याः वृषा नक्षत्रेणादाजः दीपाली लक्ष्मीश नामधेयस्य पुरोसो नक्षत्रेणातस्य मौनेश नामधेयस्य पूर्वा फल्गुनी नक्षत्रेणातस्य गणेश शेट्टी नामधेयस्य धृष्टा नक्षत्रेणातस्य राहुल नामधेयस्य कृतिका नक्षत्रेणातस्य अश्विनी शेट्टी नाम्याः अश्विनी नक्षत्रेणादाजः सुनंदा नाम्याः पूर्वाषाढा नक्षत्रेणादाजः रंजुण्ड नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य संजीव नामधेयस्य वृषरा नक्षत्रेणातस्य रूपश्री नाम्याः चित्ता नक्षत्रेणादाजः प्रदीप पाटिल नामधेयस्य कृतिका नक्षत्रेणातस्य रामो नामधेयस्य चित्ता नक्षत्रेणातस्य प्रसाद नामधेयस्य उत्तराभाद्रा नक्षत्रेणातस्य आशिका नाम्याः अश्विनी नक्षत्रेणादाजः हर्षतरण् नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य सुष्मा नाम्याः शतभिषा नक्षत्रेणादाजः लक्ष्मीनारायण भट्ट नामधेयस्य चित्ता नक्षत्रेणातस्य जयलक्ष्मी नाम्याः चित्ता नक्षत्रेणादाजः राघवेन्द्र नामधेयस्य रेवती नक्षत्रेणातस्य दानय्य नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य निश्चित शहापुर नामधेयस्य मघा नक्षत्रेणातस्य नवीन नामधेयस्य मृषरा नक्षत्रेणातस्य शशिकुमार नामधेयस्य शशिकुमार रई नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य कार्तिक राव नामधेयस्य अश्विनी नक्षत्रेणातस्य राधा नाम्याः चित्ता नक्षत्रेणादाजः लक्ष्मी नाम्याः शतभिषा नक्षत्रेणादाजः कविता नाम्याः आर्द्रा नक्षत्रेणादाजः उमेश नामधेयस्य कृतिका नक्षत्रेणातस्य विनय नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य केएल लक्ष्मी नाम्याः धनिष्ठा नक्षत्रेणादाजः देवकी नाम्याः रेवती नक्षत्रेणादाजः ज्योति शिवయ్య नायक नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य मालतेश जाडर नामधेयस्य मूला नक्षत्रेणातस्य धनंजय महादेव नायक नामधेयस्य पूर्वाषाढा नक्षत्रेणातस्य स्वपन नामधेयस्य पुष्या नक्षत्रेणातस्य गौतम नामधेयस्य धनिष्ठा नक्षत्रेणातस्य रामप्रसाद नामधेयस्य श्लेषा नक्षत्रेणातस्य प्रवीण नामधेयस्य अश्विनी नक्षत्रेणातस्य पुनीत नामधेयस्य पुना नक्षत्रेणातस्य दीक्षित नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य मान्विता नाम्याः मघा नक्षत्रेणादाजः भाग्यलक्ष्मी नाम्याः विशाखा नक्षत्रेणातस्य सुमंत भट्ट नामधेयस्य हस्ता नक्षत्रेणातस्य चंद्रकला नाम्याः रेवती नक्षत्रेणादाजः वंदिता नाम्याः रोहिणी नक्षत्रेणादाजः मंजुनाथ नामधेयस्य धृष्टा नक्षत्रेणातस्य मालतेश नामधेयस्य धृष्टा नक्षत्रेणातस्य सरोजा राजू नामधेयस्य धृष्टा नक्षत्रेणातस्य शिवकुमार नामधेयस्य शतभिषा नक्षत्रेणातस्य कृष्ण नामधेयस्य वृषरा नक्षत्रेणातस्य सान्निध्या नाम्याः पूर्वाभाद्रा नक्षत्रेणादाजः भुवन भोळार नामधेयस्य स्वाति नक्षत्रेणातस्य भुवन भोळार नामधेयस्य स्वाति नक्षत्रेणातस्य गुरुपाद नामधेयस्य श्वेन नक्षत्रेणातस्य मंजुनाथ नामधेयस्य स्वाति नक्षत्रेणातस्य ज्योति नाम्याः मूला नक्षत्रेणादाजः दीपक मुगैर नामधेयस्य उत्तराभाद्रा नक्षत्रेणातस्य प्रज्ञा आस्तत्वनायक नामधेयस्य वृषरा नक्षत्रेणातस्य श्रेयस नामधेयस्य शतभिषा नक्षत्रेणातस्य रक्षणा निधि रेड्डी नामधेयस्य आश्लेषा नक्षत्रेणातस्य प्रवीण सुरेश यादवाड नामधेयस्य चित्ता नक्षत्रेणातस्य श्रीधर रेवणकर नामधेयस्य वृषरा नक्षत्रेणातस्य नागराज नामधेयस्य अनुराधा नक्षत्रेणातस्य गुरुप्रसाद नामधेयस्य धनिष्ठा नक्षत्रेणातस्य मल्लेशप्प उत्तराषाढा नक्षत्रेणातस्य जयलक्ष्मी उत्तराषाढा नक्षत्रेणादाजः विजया नाम्याः रोहिणी नक्षत्रेणादाजः दर्शन नामधेयस्य मघा नक्षत्रेणातस्य बसप्प सागर नामधेयस्य आश्लेषा नक्षत्रेणातस्य शरणप्प नामधेयस्य अश्विनी नक्षत्रेणातस्य आनंद नामधेयस्य मूला नक्षत्रेणातस्य आनंद नामधेयस्य मूला नक्षत्रेणातस्य महादेवं नामधेयस्य पूर्वा फल्गुनी नक्षत्रेणातस्य सचिन नामधेयस्य श्रवणा नक्षत्रेणातस्य हर्षिता नाम्याः पुनसो नक्षत्रेणादाजः निसर्गा नाम्याः मघा नक्षत्रेणादाजः यञ्चित् नामधेयस्य ज्येष्ठा नक्षत्रेणातस्य स्मिता रमेश नामधेयस्य शतभिषा नक्षत्रेणातस्य ज्योति विजय कुमार नामधेयस्य पूर्वाभाद्रा नक्षत्रेणातस्य सत्या नामधेयस्य श्रवणा नक्षत्रेणातस्य प्रशांत नामधेयस्य कृतिका नक्षत्रेणातस्य शिल्पा नाम्याः श्रवणा नक्षत्रेणादाजः नागेन्द्र ब्रह्मा नाम्याः दृष्टा नक्षत्रेणादाजः तिरुमलेश नामधेयस्य विशाखा नक्षत्रेणातस्य मंजुनाथ नामधेयस्य शतभिषा नक्षत्रेणातस्य तेजस्विनी नाम्याः विशाखा नक्षत्रेणादाजः रंगनाथ नामधेयस्य चित्ता नक्षत्रेणातस्य आश्लेषा नक्षत्रेणातस्य अनामिका नाम्याः विघ्नेश भट्ट नामधेयस्य विशाखा नक्षत्रेणातस्य यशवंत रेड्डी नामधेयस्य अश्विनी नक्षत्रेणातस्य लक्ष्मी गणेश शेट्टी नामधेयस्य चित्ता नक्षत्रेणातस्य कलीवेन्दन नामधेयस्य
विशाखानकृतेनास्य वेङ्कटेशमूर्तिनामधेयस्य स्वाधीनकृतेनास्य सरस्वतीनाम्न्याः ज्येष्ठानकृतेनातायाः मल्लनगौडविरातार्नामधेयस्य श्रवणानक्षत्रेणास्य मञ्जुनाथविरातार्नामधेयस्य उत्तराफल्गुनीनक्षत्रेणास्य विकासनामधेयस्य अनुराधानकृतेनास्य यतिन्नामधेयस्य ज्येष्ठानकृतेनास्य भुवनेश्वरीनाम्न्याः पूर्वाषाढानकृतेनातायाः त्रिलोचनकुमारनामधेयस्य विशाखानकृतेनास्य हरिप्रसादनामधेयस्य पुष्यानकृतेनास्य भीष्मानाम्न्याः कृत्तिकानकृतेनातायाः रेवती नाम्न्याः स्वाधीनकृतेनातायाः अक्षयकुलकर्णिनामधेयस्य अश्विनकृतेनास्य बालचन्द्रभट्टनामधेयस्य कृत्तिकानकृतेनास्य प्रणोतिलाडनामधेयस्य मृगशिरानकृतेनास्य योगेशनामधेयस्य मूलानकृतेनास्य वनितानाम्न्याः मृगशिरानकृतेनातायाः हर्षवर्धननामधेयस्य प्रोसोनकृतेनास्य अभिरामीनाम्न्याः ज्येष्ठानकृतेनातायाः तृप्तिनाम्न्याः शविधानकृतेनातायाः गोपालसिद्धप्पनामधेयस्य रेवतीनकृतेनास्य योगी संक्वालनामधेयस्य अक्बालनामधेयस्य पूर्वाभाद्रानकृतेनास्य प्रीतिनाम्न्याः शुभनाशूरातायाः अतुलकृष्णनामधेयस्य श्रवणानकृते विश्वनाथनामधेयस्य वृषणानकृतेनास्य चेतनगौडनामधेयस्य मूलानकृतेनास्य ज्योतिनाम्न्याः नियतेनकृतेनातायाः रञ्जितकुमारनामधेयस्य चित्तानकृतेनास्य तुषारकुलकर्णिनामधेयस्य विशाखानकृतेनास्य हरितानाम्न्याः प्रोसोनकृतेनातायाः रक्षितानाम्न्याः श्रवणानकृतेनातायाः श्रीजोषीनाम्न्याः मखानकृतेनातायाः सर्वेषां सहकुटुम्बानां क्षेमस्थैर्यवीर्य अभयाजुरारोग्य ऐश्वर्याभिवृद्ध्यर्थं धर्मार्थकाममोक्षाख्यचतुर्विधफलप्रदार्थसिद्ध्यर्थं समस्तविधसौभाग्यप्राप्त्यर्थं सर्वेषाम् आस्तिकभक्तमहाजनानां सपुत्रः पुत्रिकयोः सभ्रातृकयोः साश्रितबन्धुजनमर्गयोश्च जन्माभ्यासात् जन्मप्रभृति एतत्क्षणपर्यन्तं बाल्ये वयसि कौमारे वने वार्धकेषु जाग्रत्स्वप्नसुप्त्यवस्थासु मनोवाक्कायकर्मेन्द्रियज्ञानेन्द्रियव्यापारैः कामक्रोधलोभमोहपदमात्सर्यादिभिः सम्भावितानाम् अस्मिन् जन्मनि पूर्वजन्मनि जन्मजन्मान्तरेषु च ब्रह्महत्या सुरापानस्वर्णस्तेज गुरुतल्पगमन उद्भूतानां सपरूपपातकानां निक्षिप्तायाः शरणागतायाः प्रव्राजितायाः संसर्गनिमित्तानाम् असत्प्रतिग्रह वृक्षच्छेदधान्यरोप्यवरुस्तेज शूद्रप्रेष्यत्व अन्धहीनसख्यसुतत्यागदारविक्रय मातृद्रोह पितृद्रोह गुरुद्रोह स्वामिद्रोह कृतघ्नत्वनिष्ठुरभाषणक्षेत्रहरणादि आतदाजित्वदोषपरिहारार्थं दत्तापहरण प्रेष्यत्वविघातन परवन्दन परनिन्दन परधन परदारापहरण मांसादि निषिद्धभक्षणनिमित्तानां गार्हस्थ्य पञ्चमहायज्ञादि अकरणनिमित्तानां महापातकानाम् अतिपातकानाम् उपपातकानां समपातकानां सङ्कलीकरणानां मलिनीकरणानां पात्रीकरणानां जातिभ्रंशकरणानां प्रकीर्णकानां जाग्रतः सकृत्कृतानाम् अज्ञानतश्च अभ्यस्तानां निरन्तराभ्यस्तानां चिरकालाभ्यस्तानाम् एवं नवानां नवविधानां बहूनां बहुविधानां सर्वेषां पापानां अपनोदनार्थं महादेवादीनां प्रसारसिद्ध्यर्थम् आदित्यात्मक श्रीरुद्रप्रसारसिद्ध्यर्थं शरीरे वर्तमानवर्तिष्यमाण समस्तरोगपीडपरिहारद्वारा क्षिप्र आरोग्यसिद्ध्यर्थम् इष्टदेवता कुलदेवता प्रसारसिद्ध्यर्थं प्रसादेन करिष्यमाण कर्मणः अतिशयफलसिद्ध्यर्थं परेः कृतक्रियमाण करिष्यमाण सकल मन्त्रतन्त्रयन्त्रौषधविषचूर्णप्रयोगकृत्याजनित सकल उपद्रवशान्त्यर्थम् आध्यात्मिक आदिदैविक आदिभौतिक नवनवजनित तापत्रयनिवर्त्यर्थं गृहे वसतां द्विपदां चतुष्पदां च नीरोग्यशताजुष्टसिद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे सान्निध्याभिवृद्धिपूर्वक नित्योत्सव पक्षोत्सव मासोत्सव संवत्सरोत्सवादीनां दिने दिने अभिवृद्ध्यर्थम् श्रीबसवेश्वरक्षेत्रे संकल्पित जीर्णोद्धारकार्यः निर्विघ्नैर्परिमाप्त्यर्थं श्रीबसवेश्वरस्य पूर्णानुग्रह प्रसारसिद्ध्यर्थं श्रीपरमेश्वरप्रीत्यर्थम् अतिरुद्र महायागमः प्रायश्चित्तमङ्गल शिवाराधनं कर्म करिष्ये निर्विघ्नेन परिमाप्त्यर्थं गणपति प्रार्थनं करिष्ये ओं गणानान्वा गणपतिं भवामहे कविं कवीरवश्वस्त्वं ज्येष्ठरात् ब्रह्मणां ब्रह्मणस्पद आनश्वन्नोतिभिस्सीदसादं श्रीघ्नेश्वराय नमः महागणपतये नमः प्रार्थनां समर्पयामि डोल गुड़ची ओम नमो हिरण्यबाहवे सेतान्ते दिशां च परते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां मृते नमो नमः सुन्दरादिप्रसीदते पठीतां मृते नमो नमो भक्तिदानविद्यानां मृते नमो नमो हृषेदाचोपनिषदां पूर्णतां मृते नमो नमो क्षेत्राणां ततो नमो रोहिताय खबरयक्षाणां मृते नमो नमो
प्रतिदधानेभ्यश्च ओ नमो नमः आदित्यभ्यो विषयद्भ्यश्च वो नमो नमस्यद्भ्यो विद्यद्भ्यश्च ओ नमो नमः आसीनेभ्यश्च दानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो धामद्भ्यश्च वो नमो नमः सभाभ्यश्च भावृभ्यश्च वो नमो नमः अश्वेभ्योऽश्वपरिभ्यश्च वो नमः नम आव्याधिनेभ्यो विद्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च गम्मतेभ्यश्च वो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो प्रातेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महभ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रभ्यः संग्रहीतभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कन्मानेभ्यश्च वो नमो नमः संयुक्तेभ्यो निषादेभ्यश्च वो नमो नमः ईशोकृद्भ्यो धन्मकृद्भ्यश्च वो नमो नमः मृगजुभ्यश्वनिभ्यश्च वो नमो नमः श्वभ्यश्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शिखिकण्ठाय च नमः कवर्दिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मेधुत्तमाय च सुपते च नमो ह्रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आशवे चाजिराय च नमः शीघ्रजाय च शीभ्याय च नमः ऊर्जाय च वसुन्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपकल्पाय च नमो जघन्याय च बुद्धियाय च नमः सोऽभ्याय च प्रभुयाय च नमो याम्याय च क्षेम्याय च नमः उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशिषेणाय च आसुरथाय च नमः शूराय च विन्दते च नमो वर्मिणे च वरोथिने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हन्याय च नमो धृष्णवे च प्रवर्षाय च नमो धूताय च प्रहिताय च नमो निषङ्गणे च श्रुतिपते च नमस्तीक्ष्णे वेदायुधने च नमः स्वायुधाय च सुगन्धने च नमः श्रुत्याय च वत्याय च नमः कात्याय च दीप्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च वृत्याय च नमो वृषाय च वृषाय च नमो एभ्याय च विद्युत्याय च नमः एभ्यजाय च दात्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय च नमः शम्भवे च मजोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कोल्याय च नमः पार्याय च आर्याय च नमः प्रतरणाय च उत्तरणाय च नमः आतार्याय च आद्याय च नमः शष्प्याय च भेन्याय च नमः सिगत्याय च प्रभाष्याय च नम हिरण्याय च प्रवृत्याय च नमः किंशलाय च क्षणाय च नमः कर्तने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृदयाय च ज्येष्ठाय च नमः पागं हव्याय च रदस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय लोर्प्याय च नमः ऊर्जाय च धूर्म्याय च नमः पर्याय च वह्नहव्याय च नमो गुरुमानाय च भिघ्नते च नमः आक्षिरते च प्रक्षिरते च नमो किरिकेभ्यो देवानागं हृदयेभ्यो नमो क्षीणकेभ्यो नमो विष्णुकेभ्यो आनिर्हतेभ्यो नमः आमीयुत्केभ्यः ओम शांति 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 ओम सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः प्राचीनामुखाकृति सहस्राणि सहस्रशोजे रुद्रारि होम्यां तेषाकं सहस्रजोजने वसन्तान्वसि ओम भूर्भुवस्वरों साम्ब सदाशिवरुद्रार्म आवाह्यामि आवाहित साम्ब सदाशिवरुद्रार्मः ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं करिष्ये ओं नमो भगवते रुद्राय हरि ओं नमस्ते रुद्रमण्डल उदोदशमे नमः नमस्ते अस्तुषन्मने बाहुभ्यां नमः यात ईश शिवतमा शिवं बभूवते तनुः शिवासरव्या जातवतजारो रुद्रवणया
याते रुद्रशिवा तरूरघोरापापकाशने सजानस्तवाचन्दवजागिरिषन्ताभिदाकषेः यामेषं गिरिषन्तः सेववृषत्तमः शिवाङ्गिरित्रताङ्कुरुमाशिकं सेः पुरुषं जगत् शिवे नवतसा त्वागिरिशाच्चावदामसि यथा नस्त्रवमिज्जगरजक्ष्मकं सुमना असत् अध्यबोधतु शिवक्ता प्रथमो दैव्योऽभिषक् अहेयश्च सर्वान्नम्भजन् सर्वा अष्टजातसान्यः असौ यस्ताम्रो अरुण उत बभ्रस्तमङ्गलः एते मागं रुद्राभितो दिक्षुष्टाः सहस्रो वीरागं हेड इमहे असौ यो वसत्पतिनीलग्रीवो विलोहितः उदैरङ्गोपा अदर्शन्नदर्शन्दहायः उदैरं विश्वाभूतानिदृष्टो न जातरः नमो अस्तु नीलग्रीवाय सहस्राक्षाय विद्वे अथोजे अस्थिरत्वा मोहन्तेभ्यो गणं नमः प्रमुञ्चधन्वनस्तुभोजोरार्चोर्जाम् याश्च ते हस्त इषवः पराता भगवोप अवतत्यधनुस्त्वकं सहस्राक्षरते शुभे निशीर्यशल्यानां मुखा शिवो नस्त्वना भव विद्यन्धनुःकवर्धिनो विशल्योपाणमागुंसा अनेषन्नस्तेन आभुरस्तिनि सङ्गथे याते हेतुर्मीषुत्तमहस्ते भूदेव नमः यास्मान विश्वतस्तमयक्ष्मरा परिभुजा नमस्ते अस्माभिभाजानाद्वायुत्वे उभाभ्यां नमो बाहुभ्यान्तवसन्तरे परिते धन्दरो हेतुरस्मान्वनक्तो विश्वतः अथोज ईश्वरिस्तवारे सन्निधेशितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवेशे धान्ये दिशाञ्जवरतेरमोर्मोक्षेभ्यो हरिकेशेभ्यशूनां पतजे नमो नमः सुत्युञ्जराय कृषीपते पथीतां मृतेरमोर्मोपृषाय नित्याधिनेन्तानां मृतेरमोर्मो हरिकेशायोपविधिने पुष्टानां मृतेरमोर्मो भवत्हेत्यै जगतां मृतेरमोर्मो रुद्राजा स्वामिने क्षेत्राणां मृतेरमो नमः सूतायाहं जायवनानां पतजे नमोर्मो रोहिताय स्थपतजे वृक्षाणां मृतेरमोर्मो मुद्रिणे वाणिजारक्षाणां मृतेरमोर्मो भुवन्पदे मानिवस्त्राजोहरीणां मृतेरमोर्म उत्तीर्घोषाया क्रन्दजते त्वत्तीनां मृतेरमोर्मः कृष्णवीताजिधावतेहस्वनां पतजे नमः नमः सहमानाय व्याधिनीनां मृतेरमोर्मः कुकुभाय निषङ्गिणे अस्तेनानां मृतेरमोर्मो निषङ्गिण ईषुतिमतेरस्कदानां मृतेरमोर्मो वंशदेवरिवञ्जते स्ताजूनां मृतेरमोर्मो निचेर्वे परिचरायारण्यानां मृतेरमोर्मस्त्रगाविभ्यो जिहाग्भ्यो पुष्पदां मृतेरमोर्मो सुमभ्यो नक्तन्दरभ्य प्रगन्तानां मृतेरमोर्म उष्णीषणे गिरिचराय कुलञ्चानां मृतेरमोर्म इषुमभ्यो तन्वाविभ्यस्तभो नमो नमः आतन्वानेभ्यः प्रतिदधानेभ्यस्तभो नमो नमः आयच्छद्भ्यो विसृजद्भ्यस्तभो नमो नमः स्थिद्भ्यो विद्युद्भ्यस्तभो नमो नमः आसीनेभ्यस्तदानेभ्यस्तभो नमो नमः सपद्भ्यो जाग्रद्भ्यश्च भो नमः तिष्ठद्भ्यो तावद्भ्यस्तभो नमो नमः सदाभ्यस्वामरिभ्यस्तभो नमो नमः अश्वेभ्योऽश्वपतिभ्यस्तभो नमः नमः व्याधिनीभ्यो विद्धिन्दीभ्यस्तभो नमो नमः गुणाभ्यस्तमहेभ्यस्तभो नमो नमः वृक्षेभ्यो वृक्षपतिभ्यस्तभो नमो नमः व्रातेभ्यो व्रातपतिभ्यस्तभो नमो नमः गणेभ्यो गणपतिभ्यस्तभो नमो नमः रूपेभ्यो विश्वरूपेभ्यस्तभो नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च भो नमो नमो रथेभ्यो रथेभ्यस्तभो नमो नमः रथेभ्यो रथपतिभ्यस्तभो नमो नमः सेनाभ्यस्तेनानिभ्यस्तभो नमो नमः क्षत्रभ्यः सङ्ग्रहेतृभ्यश्च भो नमो नमस्तक्षभ्यो रथकारेभ्यस्तभो नमो नमः कुलारेभ्यः कन्मारेभ्यस्तभो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यस्तभो नमो नमः इषवृद्भ्यो तन्मकृद्भ्यश्च भो नमो नमः प्रगतिभ्यस्तनिभ्यस्तभो नमो नमः सभ्यस्तवलिभ्यस्तभो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कवर्तिने च व्युत्तकेनाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिविष्टाय च नमो मीरुष्टवाय च शुभते च नमो अश्वस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च समृद्धने च नमो अग्रिजाय च प्रथमाय च नमः आसवेताजिनाय च नमः शीघ्रियाय च शीभ्याय च नमः ऊर्व्याय च वसुञ्जाय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च नमो मध्यमाय च परिष्ठाय च नमो जगज्ञाय च बुद्धिजाय च नमः सोऽभ्याय च प्रधर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च खल्याय च नमः श्लोक्याय च धान्याय च नमो ज्ञाय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय च वधिन्ते च नमो ब्रह्मिणे च परोधिने च नमो बिल्बिने च कवचने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च दाहनन्याय च नमो धृष्टवे च प्रवृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गणे च शुभते
च नमस्ते कृष्णेत वेदाग्नेत नमस्वायुधायुत सदम्बनेत नमस्तुत्यायुत नमस्यायुत नमः कात्यायुत दीप्त्यायुत नमस्तूर्यायुत सरस्यायुत नमो नाद्यायुत वैसन्तायुत नमः कूप्यायुत दावत्यायुत नमो वर्ष्यायुत वर्ष्यायुत नमो मेघ्यायुत विद्युत्यायुत नमः एभ्यजायुत आर्त्यायुत नमो वात्यायुत रेष्म्यायुत नमो वास्तव्यायुत वास्तवायुत नमः सोमायुत रुद्रायुत नमः साम्रायुत अरुणायुत नमः शृङ्गायुत वृषभदजय नमः उग्रायुत भीमाय नमो ग्रेवधाय दूरे वधाय नमो हन्त्रे हन्यसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे नमः जोभवे नमः शङ्कराय नमः यस्कराय नमः शिवाय शिवतराय नमस्तीर्थ्याय कूल्याय नमः भार्याय भार्याय नमः प्रधनाय तोत्रणाय नमः आदार्याय दादार्याय नमः शिष्याय फेन्याय नमः सिगत्याय प्रवाह्याय नम हिरण्याय प्रपथ्याय नमः किंशराय दक्षिणाय नमः कवर्धने नमस्ते नमो गोष्ठ्याय गृह्याय नमस्तुत्याय वगेष्ठ्याय नमः काट्याय वगस्करेष्ठाय नमो ओखनय्याय निवेष्ठ्याय नमः पागं नव्याय नमस्याय नमः शिष्याय हरत्याय नमो लोक्याय लोक्याय नमः ऊर्व्याय ऊर्व्याय नमः पर्ण्याय नमः नमो प्रमाणाय भिक्षते नमः आक्षिते प्रक्षिदते नमो श्रीकेभ्यो देवानागम्भदेभ्यो नमो क्षीणकेभ्यो नमो त्रिमुखेभ्यो नमः आनिर्हतेभ्यो नमः आमीर्केभ्यः द्रापे अन्धसत्पदे दरिद्रन्नीललोहिता येषां पुरुषाणाम् येषां पशूनाम् अभेर्मारोपो येषां किञ्चिदावोदे याते रुद्रशिवातनो शिवा विष्णाः भेषति शिवा रुद्रस्य भेषति ददानोवदीवसे इमागुं रुद्राय तपसे कवर्तने अक्षरद्वीराजप्रभरामहेवतिम् यथा नश्यमसद्विपदे तदुत्रे विष्णुं पुष्टङ्ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनोपयस्कृषक्षरद्वीराय तपसा विधेयपते यच्छन्दजोष्टमनुराजते पितापदश्यामतमरुद्रप्रणीतौ मानो महान्दपुतमानो अर्धकं मानो क्षन्दपुतमानुक्षितं मानो वधेः पितरम्बोधमातरं प्रजामानः सर्वोर्ध्वरीर्षः मानस्तोकेन जयमान आयुषिमानो गोषमानुष्वे शरीर्षः वीरान्मानो रुद्रभागो वधेर्हस्पन्दो नमसाभिधेमते आरात्ते गोघ्नवतपूर्षघ्ने क्षरद्वीराय सुन्दवस्मेते अस्तु क्षादरो अधिजरेव ब्रोह्यधादरश्चर्म यच्छद्विरहाः कुहिश्रुतङ्गर्तुवादं मृगन्नभिवहत्वग्रं मृडाचरित्रे रुद्रस्तमानो अन्यन्ते निबन्धुसेनाः परिणो रुद्रस्य हेदर्पणक्मरित्वेषस्योन्मदनखाचोः अवस्थिरामघवद्भस्तनुष्वमीत्यश्लोकाय प्रजागुणय मीढुष्टमशिवतमशिवोरस्वनाभव परमे वृक्ष आदिसंविधारकतिम्मधान आदरविरागं विभ्रदागहि विकिरितविलोहितनमस्ते स्वगमः यास्ते सहस्रकं हेतजोन्यवस्पन्निबन्धिताः सहस्राणि सहस्रदा बाहुवोस्तव हेतजः तासामीशारो भगवत्पराधीनामुखाकृति सहस्राणि सहस्रशोणे रुद्राणि भूम्याम् एषाकुं सहस्रजोगने धन्वारिमति अस्मिन्महत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाशितिगन्धा अश्रवाधः क्षमाददाः नीलग्रीवाशितिगन्धादिवकुं रुद्रा उपस्थिताः ये वृक्षे स्वस्तिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपरजो विशेषासः कपर्दिनः ये अन्येषु विद्यन्ति पात्रेषु विरोचनान् ये पथाम्बतिरक्षर ऐलप्रदाञ्जितः ये तीर्थानि प्रचलन्तभिकावन्तोरिषङ्गिणः एतावन्तश्चभूजागं सप्तदिशो रुद्राविदस्थिरे तेषागं सहस्रजोदने वसन्तादिमति नमो रुद्रेभ्यो जय पृथिव्याङ्गेऽन्तरिक्षे जय द्विजयशामन्तं मातो वर्षभ्योस्तेभ्यो दशप्ताजे दशदक्षिण दशप्रदीजेर्दशोदीजेर्दशोर्दास्तेभ्यो नमस्तेनो वजन्ते तं दृष्टोदस्तनोद्वे स्थितं बोधभेर्धामि हर नमः पार्वतीपतये हर हर महादेव त्र्यम्बकं यदामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकविबन्धनान् मृत्योर्मुक्षीरावणात् एते सहस्रमजितं पाशा मृत्योपत्याजहन्तवे तान् यज्ञस्माजिनामृतभानो यदामहे मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युं मे पाहि तदा ॐ शान्तिः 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 महाभिषेक स्नानं समर्पयामि युवं वस्त्राणि विवसावसाथैवोर्च्छिद्रामन्दवोर्गाः अवातिरतमृतान् विश्वार्तेन मित्रावृणासजयथे वस्त्रयुग्मं समर्पयामि यज्ञोपवीतं ब्रह्मं पवित्रं मृदामृतेर्यच्छारं पुरस्तात् आयुष्यमग्नं मदञ्जुशुभ्रं यज्ञोपवीतं बलवस्त्रैरः यज्ञोपवीतार्थे पुष्पाक्षरां समर्पयामि गन्धद्वारान्दुरादर्शान् नित्यपुष्टाङ्गृहिणीम् ईश्वरीकं सर्वभूतानां तामिहोपवेश्यं गन्धान् धारयामि अर्चित प्रार्चित प्रजमेधासो अर्चिता अर्चन्तपुत्रका उतपुरन्नधिष्ठर्चिता अक्षदां समर्पयामि आजनेते प्राग्निदूर्वारोहन्तु पुष्पैः सदाश्च पुण्डरीकाण्यमुद्रस्य गृहा इमे पुष्पाणि च समर्पयामि मम पूजां करिष्ये
ओम वामाजी नमः ज्येष्ठाजी नमः रौद्री नमः काली नमः करवेगलंडी नमः बलवेगलंडी नमः बलप्रभधन्डी नमः प्रोन्मन्डी नमः नवशक्ति पूजां समर्पयामि। ओम नमो भगवते सर्वभूतात्मने सकल गुणशक्तियुक्ताय योगाय योगपद्मपीठात्मने नमः। सुवर्णपीठं कल्पयामि स्वात्मसमस्तवचं शुद्धं त्वामद्य परमेश्वर अरण्यामि हव्यासं मूर्त्यामावाहयामि हम्बों भूर्भुवस्वरों सशक्तिसाङ्गसायुधसवाहन सपरिवार सर्वालंकार श्री सांब सदाशिवरुद्रारंभोद्भवस्वरों आवाहयामि। आवाहितो भव समस्थापितो भव सन्निहितो भव निरुद्धो भव अवगुण्ठितो भव अमृतीकरणो भव व्याप्तो भव स्पृशन्नवरदो भव क्षमस्वासान्निध्यं गुरु। ओं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। इदमर्घ्यमिदमर्घ्यं वामदेव ऋषि पुंकश्चिन्ता सदाशिवरुद्रो देवता बिभ्रद्दोर्भिः मृगभजमरो स्पृशन्नो महेशः नानालङ्कारदीप्तं सरसिदनिलयो व्याघ्रधर्मात्तमासाः ध्येयो मुक्तापरागामृतरसकलिता त्रिप्रभः पञ्चवक्त्रः रक्षः कोटिरकोटि घटितधुनिरोच्चष्करोत्तुङ्गमौलिः। इलं पृथिव्यात्मने गन्धं प्यामि आकाशात्मने वाष्पमप्यामि वायुवात्मने महाधूपं कल्पयामि छममृतात्मने नमः नैवेद्यं कल्पयामि संसोपात्मने ताम्बूलं समर्पयामि। गन्धार्विन्दोक्तारिं पूज्य सकलाराधनैः स्वस्तिनमस्तु। द्वादशनामपूजां करिष्ये। महादेवाय नमः महेश्वराय नमः शङ्कराय नमः वृषभध्वजाय नमः कृत्तिवासदे नमः कामाङ्गनाशनाय नमः देवदेवेशाय नमः श्रीकण्ठाय नमः हराय नमः पार्वतीव्रते नमः रुद्राय नमः शिवाय नमः। द्वादशनामपूजां समर्पयामि। ओम श्री सदाशिवरुद्राय नमः महागणाधीश्वराय नमः। ध्यानं समर्पयामि आवाहनं समर्पयामि पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि स्नानं वस्त्रं धूपमाघ्रापयामि। ओम वनस्पतिर्सोत्पन्नो गन्धाढ्यो धूपोत्तमः आघ्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यतां धूपमाघ्रापयामि। साध्यं त्रिवत्तयुक्तमन्दिरायोजितं मया दीपं ग्रहाण देवेश त्रैलोक्यमिरावः उद्दीप्तस्फुरातवेदोऽर्घ्यं वशोगस्तमह्यमावः जीवनं च दिशो दिश दीपं दर्शयामि। विश्वामित्र ऋषिः गायत्री छन्दस्विता देवता तत्सवितुर्वरेण्यं भर्गो देवश्रीमहि धियो यो नः प्रचोदयात् क्षममृती भव। ऋतं त्वा सत्येन परिषञ्चामि महागणाधीश्वराय श्री सामसदाशिवरुद्रार्वाणीवेद्यार्थैरं नालिखेरखण्डं च कदलीफलं दवानिवेद्यं निवेदयामि। तत्सदमृतमस्तु अमृतोपस्मृते स्वाहा। ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम ब्रह्मणे स्वाहा। कृपया परिरक्ष्यतां मध्ये मध्ये अमृतमादीयं समर्पयामि। महागणाधीश्वराय नमः साम्बसदाशिवरुद्राय नमः समर्पितात् अनिघेरखण्डं च कदलीफलं दवानिवेद्यं विसर्जयामि। तृप्तिरस्तु। अधिक पुण्यफल प्राप्त्यर्थे वेदोक्तमंगल निराजने विनियोगः। ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वीरः वेदोक्तकर्पूरमङ्गलनीराजनदीपं दर्शयामि रक्षान्धारयामि। ओम गणानां त्वा गणपतिं भवामहे कविं कवीन उपवश्यवस्त्वं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः श्रीरसादनं श्रीविघ्नेश्वराय नमः।
नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय शङ्कराय मृत्युञ्जयाय श्रीमन्महादेवाय नमः। यो वेदादो स्वरः प्रोक्तो वेदान्तैः प्रतिष्ठितः तस्य प्रगतिरेरस्य यः परः स महेश्वरः। अम्ब सदाशिवरुद्राय नमः। महागणाधीशाय नमः। वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। यानि कानि च पापानि सम्पान्तर्गतानि च तानि तानि विनश्यन्ति प्रदक्षिणपदे पदे। पापोऽहं पापकर्मात्मा पापात्मा पापसंवाह राहि मां कृपया देवशरणागतवत्सला। प्रदक्षिण नमस्कारादि सर्वोपचार पूजा समर्पयामि। पश्चात् प्रसन्नपूजां करिष्ये। महादेवान् महेश्वरान् नमः। शङ्करान् नमः। वृषभद्रान् नमः। कृत्तिवासराय नमः। कामाङ्गनाथाय नमः। देवदेवेशान् नमः। श्रीकण्ठाय नमः। हराय नमः। पार्वतीव्रते नमः। रुद्राय नमः। शिवाय नमः। प्रसन्नपूजा प्रसन्नार्घ्यं समर्पयामि। सुमुखाय नमः। एकदन्ताय नमः। कपिलाय नमः। गजकर्णकाय नमः। लम्बोदराय नमः। विकटाय नमः। विघ्नाय नमः। विघ्नाधिपाय नमः। धूम्रकेतवे नमः। गणाध्यक्षाय नमः। भालचन्द्राय नमः। गजाननाय नमः। महागणपतये नमः। प्रसन्नपूजा प्रसन्नार्घ्यं समर्पयामि। यस्य स्मृत्याजनामोक्त्या पूजादिक्रियादिषु न्यूनं सम्पूर्णदान्यादिद्योगं देतमच्युतम्। इतः पूर्वं प्राणबुद्धिदेहधर्माधिकारतः जाग्रत्स्वप्नसुप्तवस्थासु मनसा वाचा कर्मणास्ताभ्यां मिथ्यावतरेण निष्ठास्कृतं यत्कृतं यद्दत्तं यदुक्तं यदाचरितं तत्सर्वं ब्रह्मार्पणं भवतु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत्सकलं परस्मै सदाशिवाय समर्पयामि। अनेन मङ्गलशिवाराधनकर्मणा श्रीपरमेश्वरः प्रीयतां तत्सद्ब्रह्मार्पणमस्तु। स्वस्ति श्रद्धां मेधां यशः प्रज्ञां विद्यां बुद्धिं श्रियं बलम् आयुष्यं धैर्यमारोग्यं देहि मे परमेश्वर। ॐ इडादेवहोर्मनुर्यज्जनेर्बृहस्पतिरुक्था मदानिशकं श्रीषद्विश्वे देवासु उक्तवाचः पृथिवीमातर्वामाहिकं सेर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमदीन् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुवदन्तु। ॐ शान्तिः शान्तिः शान्तिः। हरिः ॐ।